यदि ह्यहं न वर्तेयम् कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः यदि हि अहम् न वर्तेयम् जातु कर्मणि अतन्द्रितः मम वर्त्म अनुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहन्न वर्तेयम् जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः यदि ह्यहन्न वर्तेयञ्जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः यदि ह्यहन्न वर्तेयञ्जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः